బడుగు బలహీన వర్గాల సంక్షేమమే ధ్యేయంగా బడ్జెట్. మీడియాతో ఆర్థిక శాఖ మంత్రి బుగ్గన రాజేంద్రనాథ్. చరిత్రలో ఎన్నికల మేనిఫెస్టోను పవిత్ర గ్రంథంలా భావించి అమలు చేసిన ఏకైక ముఖ్యమంత్రి వైఎస్ జగన్మోహన్ రెడ్డి. ఆర్థిక పరిస్థితి బాగుంటే, కోవిడ్ లేకపోయి ఉంటే అభివృద్ధి కార్యక్రమాలు మరెన్నో చేసేవాళ్లం. మా ప్రభుత్వ హయాంలో చేయాల్సిన దానికన్నా అట్టడుగు వర్గాలకు ఎక్కువ మేలు చేశాం. ओम शुक्लां वरधरं विष्णुं शशिवर्णं चतुर्भुजोपशान्तये तदेव लग्नं सिद्धं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं देवबलं तदेव लक्ष्मीपदे नेङ्घ्रेयं प्रमेयत्रे योगेश्वर कृष्णाय सर्वार्धो धनुर्धरः तत्रस्येर्विजयो भूतिर्ध्रुवान् आचम्या प्राणानायम्या हस्तं प्रक्षाल्य नमः ओम मधुसूदनाय नमः ओम त्रिविक्रमाय नमः ओम वामनाय नमः ओम श्रीधराय नमः ओम ऋषिकेशाय नमः ओम पद्मनाभाय नमः ओम दामोदराय नमः ओम दक्षिणाय नमः ओम वासुदेवाय नमः गौतमाय नमः दक्षिणाय नमः नरसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरिये नमः श्रीकृष्णाय नमः श्रीकृष्णपरब्रह्मणे सर्वदेवानां धूपोऽयं प्रतिप्रभ्यताम् धूपमाखलनेर्या फलापुष्पायाश्च पुष्पिणीः बृहस्पति प्रसूतास्तानां मुञ्चन्वाकं हसः स्वाहा उदानाय स्वाहा समानाय स्वाहा ब्रह्मणे स्वाहा नारिकेलखण्डानि ॐ पुगीफलसमायुक्तं नागमण्डितं तत्त्वसंयुक्तं ताम्बूलं प्रतिगच्छतां कर्पूरताम्बूलं निवेदयामि समस्तोपचारा विष्णो परमं पदकं सदा पश्यन्ति सूरयः दिवीवरक्षराततं तद्विप्रासोऽपिते विक्षारयत् परमं पदं नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुदेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् आनन्दकर्पूरनिरार धारयामि येडुकोंडलवाड वेंकटरमण गोविंद गोविंद या पाम पुष्पं वेदा पुष्पवान् प्रजावान् पुष्पवान् भवति चन्द्रमा वा पाम पुष्पं पुष्पवादी योक्तमन्त्र पुष्पाञ्जलिं समर्पयामि ॐ वृषशैलाधिपये वदैव तन्नः वृषशैलाधिपये फणिशैलाधिपये वदैव तन्नः श्री श्रीनिवास परमन्दनः श्री श्रीनिवास भाग्यलक्ष्मी करताङ्गे सौम्यलक्ष्मीः त्वयतु विजयतां सर्वसाम्राज्यलक्ष्मीः श्रीरमध्यस्वमायुष्यमारोग्यमाविधाक्षोभान्यं धनं भुजं बहुपुत्रलाभं शतशं वत्सरं दीर्घमायुः पुरुषेन्द्रिय आयुष्येवेन्द्रिये प्रतिष्ठति देवादे पुनर्निवेद्याः क्षेमो वै राष्ट्रस्य शीतो वातः